श्रीमते रामानुजाय नमः। श्रीमद्वरवरमुनये नमः। श्रीवादिबीकरमहागुरवे नमः. சுவாமி குருநாராயணஜீயர் திருவடிகளே சரணம். சக்கரத்தாழ்வார் திருவடிகளே சரணம். ரங்கேஷ விஜ்ஞப்திகராமயஸ்ய சகார சக்ரே ஷணுதிம் நிவృత్తயே சமாஸ்ரயேஹம் வரபூரணிம் யஹ தம் கூரநாராயண நாமகம் முனிம். சுதர்சனர் விஷயமாக சுவாமி குருநாராயணஜீயர் அருளியிருக்கக்கூடிய சுதர்சன சதகத்தினுடைய ஜுவாலாவர்ணனம். சௌதர்ஷன்யுர்ஜிஹானா திசி விதிஷி திரஸ்கிருத்ய சாவித்ரமர்ச்சிஹ பாஹ்யா பாஹ்யாந்தகார க்ஷதஜகதகதங்கார பூம்னா ஸ்வதாம்னா धोकर्जो धुरघर्झद्विबुधरिपुवधू कण्ठवैकल्यकल्या ज्वाला झाज्ज्वल्यमाना वितरतु भवताम् पीप्सया भीप्सितानि प्रत्युद्ध्यातम् मयूखैर्नभसि दिनकृतप्राप्तसेवम् प्रभाभिः भूमौ सौमेरवीभिर्द्विवरिवसितम् दीप्तिभिर्देवधाम्नाम् भूयस्यै भूतयैव स्फुरतु सकलदिग्भ्रान्तचान्द्रस्फुलिङ्गम् चाग्रम् जाग्रत् प्रतापम् त्रिभुवन विजय व्यघ्रमुग्रम् महस्तत् पूर्णे पूरैः सुधानाम् सुमहति लसतः सोमबिम्बालवाले भाहा शाकावरुद्ध क्षितिगगनधिवच्चक्रराजद्रुमस्य ज्योतिश्चत्मा प्रवाळ प्रकटित सुमनः सम्पदुत्तम् सलक्ष्मीम् पुष्णन्नासामुकेषु प्रदिशतु भवताम् सप्रहर्षम् प्रहर्षम् आराधारात् सहस्रात् पिसरति विमतक्षेपदक्षाध्यदक्षात् नाभेर्भास्वत्स नाभेर्निज विभव परिच्छिन्न भूमेश्च नेमेः आम्नायैरेककण्ठैः स्तुतमहिममहो माधवीयस्य हेतेः तत्त्वोऽधिक्ष्वेधमानम् शतसृषु चतुरः पुष्यतात् पुरुषार्थान् श्यामम् धाम प्रसृत्या क्वचन भगवदक्वापि बभ्रु प्रकृत्या शुभ्रम् शेषस्य भासा क्वचन मणिरुचा क्वापि तस्यैव रक्तम् नीलम् श्रीनेत्रकान्त्या क्वचिदपि मिथुनस्याधिमस्यैव चित्राम् व्यातन्बाणम् वितानश्रियम् उपचिनुतात् शर्मवच्चक्रभानम् संसन्त्युन्मेषमुच्चोषितपरमहसो भास्वतः कैटभारे इन्धे सन्ध्येव नक्थञ्जर विलयकरी या जगद्वन्दनीया बन्धुकच्छाय बन्धुच्छविघटित घनच्छेदमेधस्विनी सा राताङ्गी रश्मिभङ्गी प्रणुधतु भवताम् प्रत्यहोत्तानमेनः साम्यम् धूम्या प्रवृद्ध्या प्रकटयति नभस्तारका जालकानि स्फौलिङ्गीम् यान्ति कान्तिम् दिशति यदुदये मेरुरङ्गारसङ्घाम् अग्निर्मग्नार्चिरैक्यम् भजति निशा वल्लभौ दुर्लभाभौ ज्वालावर्तापि वस्तप्रहरणपतिजम् धामवस्तद्विनोतु दृष्टे धिव्योमचक्रे विगचनवझपा सन्निकासे सकाशम् स्वर्भानुर्भानुरेष स्फुटमिति कलयन् आघतो वेगतो स्या निष्टप्तो यैर्निवृत्तो विधिमिव सगसा स्पृष्टुमध्यापि नेष्ठे घर्माम् शुम्ते घटन्ताम् अहितविहतये भानवो भास्वरावः देवम् हेमाद्रितुङ्गम् पृथुभुजशिखरम् बिभ्रति मध्यदेशे नाभिर्द्वीपाभिरामाम् अरविपिनवतीम् शेषशीर्षासनस्थाम् नेमिम् पर्याय भूमिम् दिनकरकिरणा दृष्टसीमपरीत्य प्रीत्यैवश्चक्रवालाचलैव विलसन्नस्तु दिव्यास्त्ररश्मिः एकम् लोकस्य चक्षुर्द्विविधमपनुधत्कर्मणम् रत्रिनेत्रम् धात्रर्तानम् चतुर्णाम् घमयदरिगणम् पञ्चताम् षड्गुणाढ्यम् सप्तार्चि शोषिताष्टापदनवकिरणश्रेणिरज्यदशाशम् पर्यस्याद्वर्षताङ्गावयव परिभृढ ज्योतिरीति सहस्रम् उच्चण्डे यच्चिकण्ठे निभिडयति नभक्रोटमर्घोटतिध्याम् अभ्यस्य प्रौढतापग्लपितवपुरपो बिभ्रतिरभ्रपङ्क्तीः धत्ते शुष्यत्सुधोत्सो विधुरपमधुनः क्षौद्रको सस्य साम्यम्
रक्षन्त्वस्त्रप्रभोस्ते रचितसुचरितव्यष्टयो गृष्टयो वः पद्मौघौ दीर्घिकाम्भस्य वनिधरतटे गैरिकाम्भुप्रपातः सिन्धूरम् कुञ्जराणाम् दिशि दिशि गगने सान्द्यमेघप्रबन्धः पारावारे प्रवालो वनभुवि च तथा प्रेक्ष्यमाणप्रमुग्धैः साधिष्टम्बप्रमोदम् जनयतु धनुजद्वेषिणस्त्वैषराशिः भानो भानो त्वधीया स्फुरति कुमुदिनी मिथ्यते कुत्र तेजः तारास्ताराधधीरोऽस्यननलभवत स्फैरमैरम्मधार्चिः संशत्थितम् नभस्था यदुदयसमये चक्रराजांशवस्ते युष्माकम् प्रौढताप प्रभव भवगतापक्रमाय क्रमन्ताम् जग्ध्वा कर्णेषु धूर्वाङ्कुरमरिसुदृशाम् अक्षिषु स्वर्वधूनाम् पीत्वा चाम्बश्चरन्त्यस्ववृषमनुगता वल्लवेनाधिमेन गावो वश्चक्रभर्तुर्परम् अमृतरसम् प्रश्रितानाम् दुहानाः रद्धिम् स्वालोकलुप्तत्रिभुवनतमसः सानुबन्धाम् ददन्ताम् सेनाम् सेनाम् मघोनो महतिरणमुखे लम्भयम् लम्भयन्तीम् उत्से कोश्लानुदोष्णाम् प्रथमधिविशधामावलीर्यावलीडे विश्वम् विश्वम्बराध्यम् रतपदधिपधेर्लीलया पालयन्ती वृद्धिः साधीधिथीनाम् वृजिनमनुजनुर्मार्जयत्वार्जिताम्बः तप्ता स्वेनोष्मणेव प्रतिभटवपुषामस्रधाराधयन्ती प्राप्तेव शीबभावम् प्रतिदिशम् असकृत्तन्वति घूर्णितानि वंशास्तिस्फोटशब्दम् प्रकटयति पटून् यावहन्त्यट्टहासान् भासावस्यन्धनाङ्घप्रभुसमुदयिनी स्पन्दताम् चिन्तिताय देवैरासेव्यमानो धनुजभटभुजा दण्डधर्पोष्मतप्तैः आशारोधोतिलङ्घी लुटधुडुपडलीलक्ष्यडिण्ढीरपिण्डः रिङ्गज्ज्वालातरङ्ग त्रुटितरिपुतरुव्रातपादोग्रमार्गः चाक्रोवशोचिरोगः शमयतु धुरितापन्नवम् धाववह्निम् भ्राम्यन्ती संश्रितानाम् भ्रमशमनकरी छन्नसूर्यप्रकाशा सूर्यालोकानुरूपा रिपुहृदयतमस्कारिणी निस्तमस्का धारा सम्पादिनी च प्रकटितधना दीप्तिरस्त्रेषि दुर्वः चित्रा भद्राय विद्रावितविमतजना जायताम् आयताय निन्येवन्येव काशी तवसिकि झटिलज्योतिषाय नदाहम् कृत्यावृत्त्या विलिल्ये शलभशुलभया यत्र चित्रप्रभावे रुद्रोऽव्यर्धेर्दुहित्रा सह गहनगुहाम् यद्भयादप्ययासीत् धिष्याद्विश्वार्चितो वः शुभमणिभृतम् शौरिहेति प्रतापः उद्यन्बिम्बादुधारान्नयनजलहिमम् मार्जयन्नर्झरीणाम् अज्ञानध्वान्तमूर्च्छाकरझनिरजनी भञ्चनव्यञ्चिताध्वा न्यङ्कुर्वाणो ग्रहाणाम् स्फुरणमपहरन्नर्चिषः पावकीयाः चक्रेशार्कप्रकाशो दिशतु दश दिशो व्यश्नुवानम् यशो वः वर्गस्य स्वर्गधाम्नामपि धनुजनुषाम् विग्रहम् निग्रहीतुम् धातुम् सत्योभलानाम् श्रियमतिशयिनीम् पत्र भङ्गानुवृत्त्या योक्तुम् धेधीप्यते या युगपदपि पुरो भूतिमय्या प्रकृत्या सावोऽनुध्यातविद्याम् द्युतिरमृतरस स्यन्दिनी स्यान्दनाङ्गी दाहम् दाहम् सपत्नान् समरभुवि लसद्भस्मना वर्त्मना यान् क्रव्याधप्रेतभूधात्यभिलषितपुषा प्रीतकापालिकेन कङ्काळैर्कालधौतम् गिरिमिव कुरुते यस्वकीर्तेर्विहर्तुम् दृष्टिः सान् दृष्टिकम् वत्सकलमुपनयत्वा युधाग्रे शरस्य दग्धानाम् धानमानाम् सभसितनिचयैरस्थिभिः सर्वशुभ्राम् पृथ्वीम् कृत्वापि भूयो नवरुधिरझरी कौतुकम् कौणपेभ्यः कुर्वाणम् बाष्पपूरै कुचतटगसृणक्षालनैस्तद्वधूनाम् पापम् पापस्यमानम् शमयतु भवताम् शस्त्रराजस्य तेजः माघान्मोषम् नलाटानल इति मदनद्वेषिणा ध्यायतेव स्रष्ट्राप्रोन्निद्रवासाम् भुजधलपटललोषमुत्पश्यतेव वज्राग्निर्मास्मनाशम्
व्रजदिति चकितेनेव चक्रेण बद्धैः स्तोत्रैरस्त्रैश्वरस्य धृतिधुरितशतं द्योतमानाधृतिर्वः। अत नेमिवर्णनम्। शस्त्रास्त्रं शात्रवाणां शलभकुलमिव ज्वालया लेलिहाना घोषैः स्वैः क्षोभयन्ती विघटितभगवद्योगनिग्रहान् समुद्रान् व्यूढोरप्रौढचारत्रुटितपटुरटकीकचक्षुन्नधैत्या नेमिः सौधर्षणीम्बः श्रियमतिशयिनीं दाशता दाशताब्धम् धाराचक्रस्य तारा घणखणविततित्योदिदध्युप्रचारा पारावाराम्भुपूरक्वतनपिशनितोत्ताळपाताळयात्रा घोत्रात्रिस्फोटशब्दप्रकटितवसुधामण्डली चण्डयाना पन्थानम्बप्रदिश्यात् प्रशमनकुशला पाप्मनाम् आत्मनीनम् यात्रा यात्रातलोका प्रकटितवरुणत्रा समुद्रे समुद्रे सत्त्वा सत्त्वा सहोष्मा कृतसघर्दगस्पन्दधाना दधाना हानिं हानिन्दितानां जगति परिषदां धानवीनां नवीनां चक्रे चक्रेश नेमिः समुपहरतु सा सप्रभावप्रभावः यत्रामित्राधिधक्षौ प्रविशति बलिनो धामनसीमधाम्नि प्रस्थापस्थापशीर्णैः प्रगुणितसिगतो मौक्तिकैः सौक्तिकेयैः राशिर्वारामपारां प्रकटयति पुनर्वैरिधाराश्रुपूरैः वृद्धिं निर्याति निर्यापयतु सधुरितान्यस्त्रराजप्रतिर्वः कक्ष्यातौल्येन कद्रुतनयपणमणीन् कल्यधीपस्य युञ्जन् पातालान्तप्रपाति निखिलमपि तमस्वेन धाम्ना निगीर्य धैतेयप्रेयसीनां वमति हृतिहतप्रेयसां भूयसा यः चक्राग्र्याघ्रदेशो दहतु विलसितं बह्वसा वंहसां वः कृष्णाम्भोदस्य भूषा कृतनयननयव्याहतिर्भार्गवस्य प्राप्तामावेधयन्ती प्रतिभटसुदृशाम् उब्बडां बाष्पवृष्टिम् इष्टप्ताष्टापदश्री समममरचमो गर्जितैरुज्झाना कीर्तिं बख्येतकीभिः प्रतयतु सुदृशीं चञ्चला चक्रधारा वप्राणां भेदनिम्य परिणतिमखिल श्लाघनीयां दधानः शुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्षः निर्याणेनोत्कटेन प्रकटयति नवं धानवारिप्रहर्षम् चक्राधीशस्य भद्रो वशयतु भवतां स प्रतिश्चित्तवृत्तिम् नाकौकक्षत्रुझत्रुत्रुटनविघटितस्कन्धनीरन्ध्रनिर्यग् नव्यग्रव्यास्रहव्यग्रसनरसलसज्ज्वालजिह्वालवह्निम् यन्दृष्ट्वा सायुघीनं पुनरपि विदधद्याशिषो वीर्यवृद्ध्यै गीर्वाणा निर्वृणाना वितरतु स जयम् विष्णुहेति प्रधिर्वः धन्वाद्धन्यस्य धारा सलिलमिव धनं दुर्गतस्यैव दृष्टिः झात्यन्धस्यैव पङ्घो पदविहृतिरिव प्रीणनी प्रेमभाजां पथ्युर्मायाक्रियायां प्रकटपरिणतिर्विश्वरक्षा क्षमायां माया मायामिनिम्बस्त्रुटयतु महती नेमिरस्त्रेश्वरस्य त्राणं याविष्टपाणां पितरति च यया कल्प्यते कामपूर्तिः न स्थातुं यत्पुरस्तात् प्रभवति कलया व्योषधीनामधीशः उन्मेषो याति यस्या न समयनियतिं साश्रियं प्रधेयात् यङ्कृत्य द्योतमाना त्रिपुरहरदृशं नेमिरस्त्रेश्वरस्य नक्षत्रक्षोतभूतिप्रकरविकिरण श्वेतिताशावकाशा जीर्णैः पर्णैरिवध्यां जलधरपटलैश्चूर्णितैरूर्णुमाना आजावाजानवाजा नतरिभुजनतारण्यमावर्तमाना नेमिर्वात्येव चाक्री प्रणुदतु भवतां संहतं पापतूलम् क्षिप्त्वा नेपथ्यशाटीमिव जलतघटां जिष्णुकोदण्डचित्रां तारापुञ्जं प्रसूनाञ्जलिमिव विपुले व्योमरङ्गे विकीर्य निर्वेदग्ध्यानि चिन्ता प्रभृतिपरवशानन्तराधानवेन्द्रान् नृत्यन्नानालयाढ्यं नटैव तनुतां शर्मचक्रप्रधिर्वः धौर्घत्य प्रौढताप प्रतिभडविभवा वित्तधारा सृजन्ति गर्जन्ति चित्क्रियाभिर्जलदरलशिखोद्धाम सौधामनीका अव्यात्क्रव्याद्वधूटी नयनजलभरैर्दिक्षुणव्याननाव्यान्
पुष्यन्ति सिन्धुपूरान् रतचरणपतेर्नेमिकादम्बिनीवः छन्दोऽहं दानवानाम् अजसमजमिवालभ्य झाज्वल्यमाने वह्नामह्नाय जुह्वत्रिदशपरिषदे स्वसभागप्रदायी स्तोत्रैर्ब्रह्मादिगीधैर्मुखरपरिषदम् श्लाघ्यशस्त्रप्रयोगम् प्राप्तः सङ्ग्रामसत्रम् प्रतिरसुररिपो प्रार्थितम् प्रश्नुताम् वः। अत अरवर्णनम् उत्पातालातकल्पान्यसुरपरिषदामाहव प्रार्थिनीनाम् अत्वा नत्वावबोधक्षपनचनतमः श्वेपदीपोपमानि त्रैलोक्याघारभारोद्दहनसगमनिस्तम्भसम्पत्सकानि त्रायन्तामन्तिमायाम् विपथि सपदिवो अराणि सौदर्शनानि ज्वालाझालप्रवालस्थपकितशिरसो नाभिमावालयन्त्यः सिक्तारक्ताम्बुपूरैः सकलितवपुषो शास्त्रवाणी किरीनाम् चक्राघ्रीडप्ररूढा भुजगशयभुजो पघ्ननिघ्नप्रचाराः पुष्यन्ति कीर्तिपुष्पाण्यरकणकलता प्रीतयेव प्रदन्ताम् ज्वालाझालाब्धिमुग्धम् क्षितिवलयमिवा बिभ्रति नेमिचक्रम् नागेन्द्रस्येव नाभेः फनपरिषदिव प्रौढरत्नप्रकाशा दत्ताम् वो दिव्यहेतेर्मतिमरविततिख्यातसाहस्रसङ्ख्या सङ्ख्यावत्सङ्गचित्तश्रवणहरगुणस्यन्ति सन्दर्भगर्भाम् ब्रह्मेशोपक्रमाणाम् बहुविधविमतक्षोधसम्मोदितानाम् सेवायै देवतानाम् धनुजकुलरिपो पिण्डिकाध्यङ्गभाजाम् तत्तद्धामान्तसीमा विभजनविधये मानदण्डायमाना भूमानम् भूयसा वो दिशतु दशशतीम् भास्वराणाम् अराणाम् ज्वालाकल्लोलमाला निबिडपरिसराम् नेमिवेलाम् दधाने पूर्वेणाक्रान्तमध्ये भुवनमयहविर्भोजिना पुरुषेण प्रस्फूर्झत्प्राज्यरत्ने रतपदजलधा वेधमानैः स्फुलिङ्गैः भद्रम् वो विध्वमाणाम् श्रियमरविततिर्विस्तृणाना विदत्ताम् नासीरस्वैरभग्नप्रतिभडरुधिरासारधारावसेकान् एकान्तस्मेरपद्मप्रहरसहचरच्छायया प्राप्यनाभ्या मुक्तानि बाङ्कुराणि स्फुरधनलशिखादर्शित प्राक्प्रवालानि अव्याघातेन भव्यम् प्रणसतु भवताम् दिव्यहेतेरराणि धावोल्कामण्डलीव धर्मगणगहने भाडभस्येव वह्नेः ज्वालावृद्धिर्महाब्धौ प्रभयसि तमसि प्रार्तरर्कप्रभेव चक्रे या दानवानाम् हयकरटिघटा सङ्कटे झागटीति प्राज्यम् सावप्रधेयात् पदमरपरिषत्पद्मनाभायुधस्य तापाधैत्यप्रतापा तपसमुपचितात् त्रायमाणम् त्रिलोकीम् लोलैर्ज्वालाकलापैः प्रकटयदपितश्चीनपट्टाञ्चलानि छत्राकारम् शलाका इव कनककृता सौरिधोर्दण्डलग्नम् भूयासुरभूषयन्त्यो रतचरणमरस्फूर्तय कीर्तये वः नाभीशालानिकाताम् नहनसमुचिताम् मरिलक्ष्मीवशानाम् सम्यद्भारीहृतानाम् समनुविदधति काञ्चनादानपङ्क्तिम् राज्या च प्राज्यदैत्यव्रजविजयमहोत्तम्बितानाम् भुजानाम् तुल्या चक्रारमाला तुलयतु भवताम् तुलवच्चतुर्लोकम् आनेमे चक्रवाला त्विषैव वितता पिण्डिका चण्डदीप्ते दीप्ता दीपायिवारान् गहनरणतमी गायिनः पुरुषस्य शाने रोषानितानाम् रतचरणमये शत्रुशौण्डीर्यहेम्नाम् रेखा प्रत्यग्लग्ना इव भुवनमरश्रेणय प्रीणयन्तु दीप्तैरर्चिप्ररोहैर्धळभति विधृते बाहुनाळेन विष्णोः उद्यत्प्रद्योतनाभम् प्रतयति पुरुषम् कर्णिकावर्णिकायाम् चूडालम् वेदमौलिम् कलयसि कमले चक्रणाम् नोपलक्ष्ये लक्ष्मीम् स्वारामराणि प्रतिविदधतु वक्केशरश्रीकराणि धातुस्यन्धेरमन्दैः कलुषितवपुषो निर्झराम्ब प्रपातान् अर्चिष्मत्या सुमूर्ध्या रतचरणगिरेर्नेमि नाभीतटस्य व्याकुर्वाणारपङ्क्तिर्वितरतु विभुताम् विस्तृतिम् वित्तकोटि कोटिरच्छत्रपीठी कटककरिघटा चामरस्रग्विणीम् वः। अत नाभीवर्णनम्
ऐक्येन द्वादशानाम् अशिशिरमहसाम् दर्शयन्ती प्रवृद्धिम् धत्तस्वर्लोकलक्ष्म्यास्तिलक इव मुखे पद्मरागद्रवेण ध्येया धैतेयधर्पक्षतिकरणरणप्रीणिताम् भोजनाभिः नाभिर्नाभित्तमुर्यात्सुरपतिविभवस्पर्शसौदर्शिनीवः शस्त्रश्यामे सताङ्गक्षितिभृतितरलेरुत्तरङ्गे तुरङ्गैः त्वङ्घन्मातङ्गनगृहे कुपितभटमुखच्छायमुग्धप्रवाळे अस्तोकम् प्रश्नुवाना प्रतिभटजलधौ पाटवम् भाडवस्य श्रेयो वः संविधत्ताम् शितधुरितहरा श्रीधरास्त्रस्य नाभिः ज्वालाचूडालकालानलचलनसमा ढम्परा साम्परायम् यासा वासाध्यमाध्यत्सुरसुभटभुजा स्फोट कोलाहलाढ्यम् दैत्यारण्यम् दहन्ती विरचयति यशोभूतिशुभ्राम् धरित्रीम् सावश्चक्रस्य नक्रस्य धमृतितगजत्रायिणी नाभिरव्यात् विन्धन्ति सान्ध्यमर्चिर्विधलितवपुषः प्रत्यनीकस्य रक्थैः स्वायन्नक्षत्रराशिर्दिशि दिशि कणसक्किकसैकीर्यमाणैः नाकौकपस्मलाक्षी नवमदहसितच्छायया चन्द्रपादान् राताङ्गी विस्तृणाना रसयतु कुशलम् पिण्डिका यामिनीभः निस्सीमम् निःसृताया भुजधरणिधरा घाटतकैटभारे आशाकुलङ्गशर्धे रहितबलमहाम्भोधिमासादयन्त्याः चक्रज्वालापघायाश्चरधरलहरीमालिका धन्तुराया बिभ्रत्यावर्तभावम् भ्रमयतु भुवने पिण्डिकावप्रशस्तिम् पाणौ कृत्वा हवाग्ने प्रतिभटविजयोपार्जिताम् वीरलक्ष्मीम् आनीतायास्ततोऽस्याः स्वसविधमसुरद्वेषिणा पुरुषेण प्रासादम् वासहेतोर्विरचितमरुणैरश्मिभिः सूचयन्ती नाभिर्वो निर्मिमीताम् रतचरणपथेर्निर्वृतिम् निर्विघाताम् डिण्डीरा पाण्डुगण्डीररिवतिमुखै पिण्डिका कृष्णहेतेः उच्छण्डाश्रुप्रवर्षैरुपरतितिलकैरुक्तशौण्ढीर्यचर्या धित्रग्रामाधिपत्यद्रुहिणमतमसी दूषिताक्षक्षमाभृत् सेवा हेवाकपाकम् शमयतु भवताम् कर्मशर्म प्रतीपम् पर्याप्तामुन्नतिम् या प्रतयति कमलम् यातिरो भाव्यभाति सृष्टुसृष्टेर्धवीयकुवलयमहितम् या बिभर्ति स्वरूपम् भूम्ना स्वेनान्तरिक्षम् कभळयति च या सा विचित्रा विदग्धा दैतेयाराधिनाभिर्द्रविणपदिपदद्भेषिणीम् सम्पदम् महा वाणी वाङ्गैश्चतुर्भिर्सदसि सुमनसाम् द्योतमानस्वरूपा बाह्वन्तस्ता मुरारेर्अभिमतमखिल श्रीरिव स्पर्शयन्ती दुर्गे उग्राकृतिरिहा त्रिभुवनजननस्तेम संहारधुर्या मर्यादालङ्कनम् वहा क्षपयतु महतीहेति वर्यस्य नाभिः स्रग्भिः सन्धानझाभिर्मधुरमधुरसस्यन्द सन्दोहिनीभिः पाटीरै प्रौढचन्द्रा तपचयशुषमा लोपनैर्लेपनैश्च धूपैः कालाघरूणाम् अपि सुरसुदृशो विस्रमर्चासु यस्याः गन्धम् रुन्धन्ति सावश्चिरम् असुरभितो नाभिरव्यात् अभव्यात् अम्हः संहत्य दग्ध्वा प्रतिजनिजनितम् प्रौढसंसारवन्या धूराद्धन्यान् अधन्यान् महति विनतिभिर्धामनि स्थापयन्ति विश्रान्तिम् शाश्वतीम् ह्या नयति रमयताम् चक्रराजस्य नाभिः संयन्मो मुह्यमानधृदश रिपुदशा साक्षिणी सा अक्षिणी वः अत अक्षवर्णनम् श्रुत्वा यन्नाम शब्दम् श्रुतिपथकटुकम् धेवनक्रीडनेषु स्वर्वैरिस्वैरिवत्यो भयविवसति यः कातरन्यस्तशाराः मन्दाक्षम् यान्त्यमन्धम् प्रतिवधिमुखैर्दर्शितोत्प्रासदर्पैः अक्षम् सौधर्षणम् तत्क्षपयतु भवताम् एधमानाम् धनायाम् व्यस्तस्कन्दम् विशीर्ण प्रसवपरिकरम् प्रदभद्रोपमर्ध्रम् सम्यत् वर्षासु तर्षातुरकघपरिषत्पीतरक्तोदकासु अक्षम् रक्षस्तरूणामशनिबदशनैरापधन्मूर्ध्नि स्ताधस्त्राधीशितुरुभस्थभकितयशसो द्वेषिणाम् क्लोषणाय दीक्षाम् सङ्ग्रामसत्रे महति कृतवतो दीप्तिभिः संहताभिः जिह्वाले सप्तजिह्वे धनुजकुलहविर्जिह्वतो नेमि जिह्वा
वैकुण्ठास्त्रस्य कुण्डम् महदिव विलसत्पिण्डिका वेधि मध्ये दिश्याद्दिव्यर्धिदेश्यम् पदमिह भवतामक्षतोन्मेषमक्षम् तुङ्गा घोरदृशृङ्गा धनुजविजयिनः स्पष्टधानोद्यमानाम् शत्रुस्तम्भे रमाणाम् शिरसि निपततस्रस्त मुक्तास्ति पुञ्जे रक्तैरभ्यक्तमूर्तेर्विधलनघलितेर्व्यक्तवीरायितर्धेः अर्यक्ष्यस्यारिभङ्गम् जनयतु जगताम् ईडितम् क्रीडितम् वहा उन्मीलत्पद्मरागम् कटकमिव धृतम् बाहुना यन्मुरारेर्दीप्तान् रश्मीन् दधानम् नयनमिव यथुत्तारकम् विष्टपस्य चक्रयशार्कस्येद्भा परिधिरभिततद्धैत्यहत्यामिव ध्राक् अक्षम् पक्षे पतित्वा परिघटयतु तत्र तिष्ठाम् प्रतिष्ठाम् क्रीडत्प्राक्रोडदंष्ट्राहतिदलितहिरण्याक्षभक्षकवाट प्रातुर्भूत प्रभूत शतझ समुद्धितारुण्यमुद्रम् समुद्रम् उन्मीलत् किंशुकाभैरुभासितमितैर्अंशुभिः संशयघ्नीम् अक्षम् चक्रस्य धत्तामगसतशमनम् दाशुषीम् शेमुषीम् वहा पद्मोल्लासप्रदम् यज्जनयति जगतीम् यदमानप्रबोधाम् यस्य छाया समाना लसति परिसरे रोहिणी तारकाग्र्या नानाहेत्युन्नतत्वम् प्रकटयति च यत्प्राप्तकृष्णप्रयाणम् द्रेधा भिन्नस्य धाम्नः समुधेव तत्पाथुवश्चाक्रमक्षम् शोचिर्भिपद्मरागद्रवसमशुषमैः शोभमानावकाशम् प्रत्यग्राशोघराघ प्रतिभडवपुषा भूषितम् पुरुषेण अन्धस्वच्छन्दमग्नोत्थितभृकुतनयम् क्षत्रियाणाम् क्षतानाम् आरब्धम् शोणितोधैः सरैव भवतो दिव्यहेत्यक्षमव्यात् मत्थानाम् इन्द्रियाणाम् कृतविषयमहाकाननक्रीडनानाम् स्रष्टुम् चक्रेश्वरेण ग्रहणधिषणया वारिवद्भारणानाम् गम्भीरम् यन्त्रघर्तम् कमपि कृतधियो मन्मते यत्प्रधेयात् स्थूलाम् संविधम् वस्त्रजगदभिमतस्थूलक्षम् तदक्षम् प्राणादीन् सन्नियम्य प्रणिहितमनसाम् योगिनामन्तरङ्गे तुङ्गम् सङ्कोच्यरूपम् विरचितधाराकाशकृच्छ्रासिकेन प्राप्तम् यत्पूरुषेण स्वमहिमसदृशम् धामकामप्रदम् वहा भूयात्तद्भुर्भुवस्वस्त्रयवरिवसितम् पुष्कराक्षायुधाक्षम् विद्वान्विद्रेण धाम्ना चरणनकभुवा बद्धवासस्य मध्ये चक्राध्यक्षस्य बिभ्रति परिहसितजपापुष्पकोशान् प्रकाशान् शुभ्रैरभ्रैरदभ्रैः शरदि ततयितो व्योमविभ्राजमानम् प्रातस्ताधित्यरोचिस्ततमिव भवतः पातुराताङ्गमक्षम् श्रीवाणी वाङ्मृढान्यो विदधति भजनम् शक्तयो यस्य दिक्षु प्राहव्यूहम् यथाध्यम् प्रथमोऽपि गुणम् भारती पाञ्चरात्रि घोराम् शान्ताम् च मूर्तिम् प्रतयति पुरुषः प्रार्थनाभिः भक्तानाम् यस्य मध्ये दिशतु तदनगाम् अक्षमध्यक्षताम् वहा रक्षपक्षेण रक्षक्षतम् अमरगणम् लक्ष्य वैलक्ष्यमाजौ लक्ष्मीम् अक्षीयमानाम् बलमतनभुजे वज्रशिक्षाणपेक्षे निक्षिप्य क्षिप्रमध्यक्षयति जगदि यत् अक्षताम् दिव्यहेतेः अक्षामाम् अक्षमाम् तक्षपयतु भवताम् अक्षजिल्लक्षमक्षम् अथ पुरुषवर्णनम् ज्योतिश्चूडालमौलिस्त्रिनयनवदन षोडशोत्तुङ्गबाहुः प्रत्यालीढेन तिष्ठन् प्रणवशरधराधारषट्कोणवर्ती निःसीमेन स्वधाम्ना निखिलमपि जगत्क्षेमवन्निर्मिमाणः भूयात्सौदर्शनो वप्रतिभटपुरुषः पूरुषः पौरुषाय वाणी पौराणिकीयम् प्रतयति महितम् प्रेक्षणम् कैटभारे शक्तिर्यस्येषु दंष्ट्रा नकपरशुमुखव्यापिनी तत्विभूत्याम् कर्तुम् यत्तत्त्वबोधो न निषिदमतिभिर्नारदाध्यैश्च शक्यः दैवीम् वो मानुषीम् च क्षिपतु सविपदम् दुष्ट्ररामस्त्रराजः रूढस्तारालवाले रुचिरधलचयः श्यामलैः शस्त्रजालैः ज्वालाभिः सप्रवाळप्रकटितकुसुमो बद्धसङ्गैः स्फुलिङ्गैः प्राप्तानाम् पादमूलम् प्रकृतिमधुरया छायया तापहृद्वः दत्तामुद्धो प्रकाण्डम् फलम् अभिलषितम् विष्णुसङ्कल्पवृक्षः
धाम्नामैरं मधानां न चयमिव चिरस्थायिनां द्वादशानां मार्तण्डानां समूढं महैव बहुलां रत्नभासां विवर्तिम् अर्चिसङ्घातमेकीकृतमिव शिखिनां भाडवाग्रेसराणां सङ्कन्थे यस्य रूपं स भवतु भवतां तेजसे चक्रराजः उग्रं पश्याक्षमुद्यद्भ्रुकुटिसमुकुटं कुण्डलीस्पष्टदंष्ट्रम् चण्डास्त्रैर्बाहुदण्डैर्लसदनलसमक्षोमलक्ष्योरुकाण्डम् प्रत्यालीडस्तपादं प्रतयतु भवतां पारणव्यग्रमग्रे चक्रे चौकालकाले ऋतभटविकटाटोक उपायरूपम् उग्रं पश्याक्षमुद्यद्भ्रुकुटिसमुकुटं कुण्डलीस्पट्टदंष्ट्रम् चण्डास्त्रैर्बाहुदण्डैर्लसदनलसमक्षोमलक्ष्योरुकाण्डम् प्रत्यालीडस्थपादं प्रतयतु भवतां पारणव्यग्रमग्ने चक्रे शोकालकाले ऋतभटविकटाटोपलोपायरूपम् चक्रं कुन्धं कृपाणं परशुहृतवहावङ्कुशं दण्डशक्ति शङ्खं कोदण्डपाशौ हलमुसलगधा वज्रशूलांश्च हेतीन् धौर्भिः सव्यापसर्व्यैर्दधदतुलबलस्तम्भितारातिदर्पैः व्यूहस्तेजोऽभिमानी नरकविजयिनो जृम्भतां सम्पते वः पीतं केशे रिपोरप्यसृजिरतपते संश्रितेऽप्युत्कटाक्षम् चन्द्राधःकार्यन्त्रे वपुषि च धरणे मण्डले च स्वराङ्गम् हस्ते वक्त्रे च हेतिस्तभकितम् असमं लोसने मोचने च स्थातस्थोकायधाम्ने सुरवरपरिषत् सेवितं दैवतं वः चित्राकारैः स्वचारैर्मित सकलजगज्जागरूकप्रतापः मन्त्रं तन्त्राणरूपं मनसि कलयतो मानयन् आत्मगुह्यान् पञ्चाङ्गस्फूर्तिनिर्भर्तितरिपुविजयो दामषण्णां गुणानां लक्ष्मीं राजासनस्थो वितरतु भवतां पुरुषश्चक्रवर्ती अक्षावृद्राभ्रमालान्यरविवरलुटच्चन्द्रचण्डद्युतीनि ज्वालाज्वालावलीडस्फुटधुडुपडली पाण्डुदिङ्मण्डलानि चक्रान्ताक्रान्तचक्राचलचलितमहि चक्रवालार्तशेषाणि अस्त्रग्रामाग्रिमस्य प्रणुदत भवतां प्रार्थितप्रस्थितानि शूलं त्यक्तात्मशीलं शुनिरणकघृणिपट्टिसस्पष्टसादः शक्तिशाली न शक्तिः कुशलमकुशलं कुण्ठधारकुटारः दण्डश्चण्डत्वशून्यो भवति तनुधनुर्यत्पुरस्तात्सवस्तात् त्रस्ताशेषास्त्रगर्वोऽर्थचरणपतिः कर्मणे शार्मणाय शृण्णाझाणेयभृन्दं शुभितरतगणं सन्नसान्नाह्ययूतम् श्वेलासम्रम्भहेला कलकलविघलत्पूर्वगीर्वाणगर्वम् कुर्वाण्णः साम्भरायं रतशरणपतिं श्रेयसीं वप्रशस्तिम् दुग्धां दुग्धाब्धिभासं भयविवससुनासीनरासीनवर्थी दृह्यद्रोशालिमालिप्रकरणरभसोत्तानिते वैनतेये विभ्रातिद्राक्प्रयुक्तः प्रतनभुवि परा वर्तमानेन भर्त्रा निर्जित्य प्रत्यनेकं निरवधिकचरद्हस्तिकस्वीयरत्यं पत्यं विश्वस्य धाश्वान् पदमिह भवतो हेतिरिन्द्रानुजस्य नन्दिन्यानन्दशून्ये गलति घृणपतौ व्याकुले बाहुलेये चण्डे चाकित्यकुण्डे परमतपरिषदि प्राप्तवत्यां प्रमादम् उज्जित्याझौ बलिष्ठं बलिच भुजवनं यो दधावादिभिक्षोः भिक्षां तत्प्राणरूपां स भवदकुशलं कृष्णहेतिः क्षिणोतु रक्तौधाव्यक्तमुक्ता फलललितललद्बीचिवृद्धौ महाब्धौ सन्ध्यासम्बद्धधारा झरधरशबला काशनीकाशकान्तौ गम्भीरारम्भमम्बश्चरम् असुरकुलं वेदविघ्नं विनिघ्नन् निर्विघ्नं वप्रसूतां व्यपगतविपदं सम्पदं चक्रराजः काशी विप्लोषचैध्यक्षपणधरणिजद्वंससूर्याभिधान ग्राहद्भेदात्ममाली त्रुटनमुखकथा वस्तुसत्कीर्तिघाताः गीयन्ते किन्नरीभिर्कनकगिरिगुहा गेहिनीभिर्यदीयाः धेयाधैतेयवैरीश्च सकलभुवनश्लाघनीयां श्रियं वः नानावर्णान् विवृण्वन् विरचितभुवनान् ग्रहान् विग्रहान् यः चक्रे स्वष्टा सुमृष्टा सुरवरतरुणी कण्टकस्तूरिकेषु आताराधर्णमालापदिषु वसति यः पुरुषो वत्सधेयात् व्यद्धैरुद्धूतसद्भैरुपहितमबहिर्ध्वान्तमध्वान्तवर्ती
द्वात्रिंशत् षोडशाष्ट प्रभृतिभृतभुज स्फूर्तिभिर्मूर्तिभेदैः कालाद्यै चक्रषट्के प्रकटित विभव पंचकृत्यानुरूपम् अर्थानामर्थितानाम् अहरहर अखिलं निर्विलम्भैर्विलम्बैः कुर्वाणो भक्तवर्गं कुशलिनमवताधायुधग्रामणिर्वः कोणैरर्णैर्सरोजैरपि कपिशगुणैर्षड्भिरुद्भिन्नशोभे शिवाणी पूर्विकाभिर्दधति विकसतः शक्तिभिः केशवादीन् तारान्ते भूपुराधौ रथचरणगधाशार्ङ्गकट्काङ्किताशे यन्त्रे तन्त्रोदितेव स्फुरतु कृतपथम् लक्ष्मलक्ष्मी सकस्या तंष्ट्राकान्त्या कढारे कपटकिटितनो कैडभारे रथस्थात् ऊर्ध्वं हासेन विद्धे नरहरिवपुषो मण्डले वासवीये प्राक्प्रत्यक्सान्त्यचान्द्रच्छविभरभरिते व्योम्नि विद्योतमानः दैतेयोत्पातशंसी रविरिव रहयत् अस्त्रराजोर्जम्भः कोणे क्वापि स्थितोऽपि त्रिभुवनपि ततश्चन्द्रधामापि रूक्षः रत्नच्छायोऽपि कृष्णाकृतिनलमयोऽप्याशितत्राणकारी धारासारोऽपि दीप्तो दिनकररुचिरेऽप्युल्लसत्तारकश्रीः चक्रे सच्चित्रभूमा वितरतु विमतत्रासनं शासनं वः शुक्लश्चक्रस्तवस्ते सह दहनकलां कालतेयं न काल किं वो रक्षांसि रक्षा तव फलतु पते यादसां पादसेवा वायो हृद्योऽसि भर्तुस्त्यज धनदमदं सेव्यतां त्र्यम्बकेति प्राहुर्यद्यन्त्रपालास्तधनुजविजयी हन्तु तन्त्रालुतां महा गायत्र्यर्नारचक्रे प्रथममनुसकस्मेरभद्रारविन्दे बिम्बं मन्ये त्रिकोणं महति धीजयात्यष्टशक्तौ रिषन्ना शौकं वो शोकमूले पदसविदलसद्भीम भीमा पुंसो दिव्यास्त्रधामा पुरुषहरिमयी मूर्तिरस्य त्वपूर्वा पाश्चात्याशोकपुष्पप्रकरणिपतितैः प्राप्तरागं परागैः सन्ध्यारोचिसगन्धैः स्वपदशशधरं प्रेक्ष्य तारानुशक्तम् पद्मानां बद्धकोशान् निवसुरनिभैरञ्चलीन् कल्प्यमानान् चक्रादेशोऽभिनन्दन् प्रतिशतु सुदृशीम् उत्तमश्लोकतां वः रक्ताशोकस्य वेदस्य च निहितपथं प्राप्तशाकस्य मूले चक्रैरस्त्रैस्तथाध्यैरपि महितचतुर्द्विश्चतुर्बाहुदण्डम् आसीदं भासमानं स्थितमपि भयतस्त्रायतां तत्त्वमेकम् पश्चात्पूर्वत्रभागे स्फुटनरहरिता मानुषं जानुषाद्वः प्राणे धत्तप्रयाणे मुषितदिशि त्यक्तसारे शरीरे मत्यां व्यामोहवत्यां सतमसि मनसि व्याहृते च चक्रान्तर्वर्तिमृत्युप्रतिभयमुभयाकारचित्रं पवित्रम् तेजस्तत्तिष्ठतां वस्त्रिदशकुलधनं तीक्ष्णं तीक्ष्णदंष्ट्रम् यस्मिन् विन्यस्य भारं विजयिनि जगतां जङ्गमस्तावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यत्युदारान् विहारान् आरोग्यं भूतिमायुः कृतमिह बहुना यद्यदास्तापदं वः तत्तः सत्यः समस्तं दिशदुषपुरुषो दिव्यहेत्यक्षवर्ती यस्मिन् विन्यस्य भारं विजयिनि जगतां जङ्गमस्तावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यत्युदारान् विहारान् आरोग्यं भूतिमायुः कृतमिह बहुना यद्यदास्तापदं वः तत्तः सत्यः समस्तं दिशदुषपुरुषो दिव्यहेत्यक्षवर्ती पद्यानां तत्त्वविद्याद्युमणिगिरिशवीध्यङ्क संख्याधराणाम् अर्चिष्वङ्गेषु नेम्यादिषु च परमतः पुंसि षड्विंशतेश्च सङ्कैः सौदर्शनं झट्पटति कृतमिदं कुरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीम् पद्यानां तत्त्वविद्याद्युमणिगिरिशवीध्यङ्कसङ्ख्याधराणाम् अर्चिष्वङ्गेषु नेम्यादिषु च परमतः पुंसि षड्विंशतेश्च सङ्कैः सौदर्शनं यत्पठति कृतमिदं कुरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीम् रङ्गेशविज्ञप्तिकरामयस्य चकारचक्रे शनुकिं निवृत्तये समाश्रयेऽहं वरपूरणीं यः तं कुरनारायणनामकं मुनिम् इति
श्री कुरनारायण झय्यर विरचित श्री सुदर्शन शतकम संपूर्णम्।